सप्ततितमः सर्गः। अयोध्याप्रवेशः। गते रामे प्रशान्तात्मा रामो दाशरथिर्धनुः वरुणाय प्रमेयाय ददौ हस्ते ससायकम् अभिवाद्य ततो रामो वसिष्ठप्रमुखान् ऋषीन् पितरं मिह्वलं दृष्ट्वा प्रोवाच रघुनन्दनः जामदग्न्यो गतो रामः प्रयातु चतुरङ्गिनी अयोध्याभिमुखी सेना त्वया नाथेन पालिता रामस्य वचनं श्रुत्वा राजा दशरथस्तुतं बाहुभ्यां सम्परिष्वज्य मूर्ध्नि चाघ्राय राघवं गतो राम इति श्रुत्वा रिट्टः प्रमुदितो नृपः पुनर्जातं तदा मेने पुत्रमात्मानमेव च चोदयामास तां सेनां जगामाशु ततः पुरीं पताकाध्वजिनीं रम्यां तूर्योत्कुष्ठनिनादितां सिक्तराजपथां रम्यां प्रकीर्णकुसुमोत्करां राजप्रवेशसुमुखैः पौरैर्मङ्गलवादिभिः सम्पूर्णां प्राविशद्राजा जनौघैः समलङ्कृतां पौरैः प्रत्युद्गतो दूरं द्विजैश्च पुरवासिभिः पुत्रैरनुगतः श्रीमान् श्रीमद्भिश्च महायशाः प्रविवेशगृहं राजा हिमवत्सदृशं प्रियम् आनन्दस्वजनैराजा गृहे कामैः सुपूजितः कौसल्या च सुमित्रा च कैकेयी च सुमध्यमा वधूप्रतिग्रहे युक्ता याश्चान्या राजयोषितः ततः सीतां महाभागमूर्मिलां च यशस्विनीं कुशध्वजसुते चोभे जगृहुर्नृपपत्न्यः मङ्गलालापनैश्चैव शोभिताक्षेमवाससः देवतायतनान्यासु सर्वास्थाः प्रत्यपूजयन् अभिवाद्याभिवाद्यांश्च सर्वा राजसुतास्तदा स्वं स्वं गृहमथासाद्य कुबेरभवनोपमं गोभिर्धनैश्च धान्यैश्च तर्पयित्वा द्विजोत्तमान् रेमिरेमुदिताः सर्वा भर्तृभिः सहिता रहाः कुमाराश्च महात्मानो वीर्येणाप्रतिमा भुवि कृतदाराः कृतास्त्राश्च सधनाः सहृज्जनाः शुश्रूषमाणाः पितरं वर्तयन्ति नरषभाः काले काले तु नीतिज्ञास्तेषयन्तो गुरुं गुणैः कस्यचित्वथ कालस्य राजा दशरथः सुतं भरतं कैकेयीपुत्रमब्रवीद् रघुनन्दनः अयं कैकेयराजस्य पुत्रो वसतिपुत्रका त्वान्नेतुमागतो वीर युधाजिन्मातुलस्तव श्रुत्वा दशरथस्यैतद्भरतः कैकेयीसुतः गमनायाभिचक्राम शत्रुघ्नसहितस्तदा आपृच्छ पितरं शूरो रामं चाक्लिष्टकारिणं मातृश्चापि नरश्रेष्ठशत्रुघ्नसहितो ययौ युधाजित्प्राप्य भरतं सशत्रुघ्नं प्रहर्षितः स्वापुरं प्रविशद्वीरः पिता तस्य तुतोषः घते च भरते रामो लक्ष्मणश्च महाबलः पितरं देवसङ्काशं पूजयामासतुस्तदा पितुराज्ञां पुरस्कृत्य पौरकार्याणि सर्वशः चकार रामो धर्मात्मा प्रियाणि च हितानि च मातृभ्यो मातृकार्याणि कृत्वा परमयन्त्रितः गुरूणां गुरुकार्याणि काले कालेऽन्ववैक्षत एवं दशरथः प्रीतो ब्राह्मणानैगमास्तदा रामस्य शीलवृत्तेन सर्वे विषयवासिनः तेषामतियशा लोके रामः सत्यपराक्रमः स्वयं भूरिवभूतानां बभूव गुणवत्तरः रामस्तु सीतया सार्धं विजहार बहून् ऋतून् मनस्वी तद्गतमना नित्यं हृदि समर्पितः प्रिया तु सीता रामस्य दाराः पितृकृता इति गुणाद्रूपगुणाच्चापि प्रीतिर्भूयोऽभ्यवर्धत तस्याश्च भर्ता द्विगुणं हृदये परिवर्तते अन्तर्गतमभिव्यक्तमाख्यातिहृदयं हृदा तस्य भूयो विशेषेण मैथिली जनकात्मजा देवताभिः समारूपे सीता श्रीरिवरूपिणी तया स राजर्षिसुतोभिरामया समे युवानुत्तमराजकन्यया अतीव रामः शुशुभेति कामया विभुश्रिया विष्णुरिवामरेश्वरः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याप्रवेशो नाम सप्ततितमः सर्गः।